શ્રી ગણેશાય ન જય શ્રી કૃષ્ણ મિત્રો ઉત્સવનો મહિમા ચેનલમાં આપનું સ્વાગત છે મિત્રો આજના વિડીયોમાં આપણે ગણેશજીના એકસો આઠ નામ સાંભળીશું ઓમ વિનાયકાય નં વિઘ્નરાજાય ઓમ શિવપ્રયાય નમ ઓમ ગૌરીપુત્રાય ઓમ ગણેશરાય નમ ॐ सर्वमिकाय नमः ॐ स्कन्दग्रजाय नमः ॐ सर्वतनयाय नमः ॐ सृष्टिकर्त्र्यय नमः ॐ देवानुकार्चिताय नमः ॐ शिवाय नमः ॐ शाय नमः ॐ बुद्धिप्रियाय नमः ओं ब्रह्मचारिणे नमः ॐ शान्ताय नमः ॐ गजाननाय नमः ॐ द्वौमातुराय नमः ॐ मुनिस्तुल्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्ताय नमः ॐ चतुर्बहवे नमः ॐ चतुराय नमः ॐ शक्तिसंयुताय नमः ॐ लम्बोदराय नमः ॐ सुर्वकर्णाय नमः ॐ हैरम्बाय नमः ॐ ब्रह्मविद्माय नमः ॐ कालाय नमः ॐ शुभगाय नमः ॐ शुराय नमः ओम वागीशाय नमः ओम सिद्धिदायकाय नमः ओम दुर्वा बिल्वप्रियाय नमः ओम कांताय नमः ओम पापहरिणा नमः ओम कृतागमाय नमः ओम समाहिताय नमः ओम वक्रतुंडाय नमः ओम श्रीपदाय नमः ॐ सौम्याय नमः ॐ अव्ययाय नमः ॐ पुताय नमः ॐ दशाध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्वाच्छदे नमः ॐ गृहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्नि नमः लोचनाय नमः ओम पाशाकुशधराय नमः ओम चंडाय नमः ओम गुणातीताय नमः ओम निरंजनाय नमः ओम, ओम अकलमशाय नमः ओम स्वयं सिद्धय नमः ॐ सिद्धिमितपदाम्बुजाय नमः ॐ बीजपुरप्रियाय नमः ॐ अव्यक्ताय नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने नमः ॐ विद्यातिप्रयाय नमः ॐ वितभयाय नमः ॐ गदिने नमः ओम चकने नमः ओम इक्षुचाय धृते नमः ओम ओम भक्त कांक्षित दात्रे नमः ओम अच्युताय नमः ओम केवलाय नमः ओम सिद्धिदाय नमः ओम सच्चिदानंद विग्रहाय नमः ओम ज्ञानिने नमः ॐ मयायुताय नमः ॐ ब्राह्मस्काय नमः ॐ दान्ताय नमः ॐ भववर्जिताय नमः ॐ प्रमथदैत्यभयदाय नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीबलप्रदाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ श्रीसाय नमः ओम ओं श्रीपातस्तुतिद्रीपूते नम ओं जटिने नम ओं वमरेश्वराय नम ओं चंद्रचूडा नम ओं नागोपवीति नम ओं श्रीकंठा नम ओं ओम प्रदा नम ओं वतिने नमः ॐ स्थूलकण्ठाय नमः ॐ त्रयाकत्रे नमः ॐ सामघोषप्रियाय नमः ॐ अग्रण्याय नमः ॐ पुरुषोत्तमाय नमः ॐ स्थूलटुण्डाय नमः ॐ ग्रामण्ये नमः ॐ गण्याय नमः ॐ स्थिराय नमः ॐ वृद्धिदाय नमः ॐ व्यक्तमूर्तये नमः ॐ अमूर्तिकाय नमः ॐ पार्वतशङ्करोत्सङ्ग नमः ॐ खेलनोत्सवलालसाय नमः ઓમ સમસ્ત જગદાધારાય જગદાધારા વરમૂષક વાહનાય ઓમ નચિતાય નમ પ્રસન્નાત્મને ઓમ સર્વસિદ્ધિપ્રદાયકાય પ્રદાયકા ગજાનન ગણપતિ મહારાજની જય તો મિત્રો આજના વિડીયોમાં આપણે ગણેશજીના એકસો આઠ નામ સાંભળ્યા આશા છે વિડીયો પસંદ આવ્યો હશે વિડીયો પસંદ આવે તો લાઇક શેર તથા અમારી ચેનલ જો તમે પહેલીવાર જોઈ રહ્યા હોય તો સબસ્ક્રાઈબ કરવાનું ભૂલશો નહીં સર્વે ભક્તોને મારા જય શ્રી કૃષ્ણ